अस्य श्री पंचमुख हनुमान मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पंचमुख विराट हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रैं अस्त्राय फट् इति दिग्बन्धः। श्री गरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरं यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धितं पूर्वं तु वानरं वक्तं कोटिसूर्यसमप्रभं दष्टाकरालवदनं भ्रुकुटे कुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुषं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभूपमं पातालसिंहवेताळ ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जगान् शरणं तस्यात् सर्वशत्रुहरं परं ज्ञात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं कट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमुदकीं वृक्षं धारयन्तं कमण्डलुं बिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान् विदुजालानि धारयन्तं भजाम्यहं प्रेतासनुपविष्टन्तं सर्वाभरणभूषितं दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चाशमच्युतमनेकविचित्रवर्णं वक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकुटैरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहार मामृक्ष श्रीमन्नापरमुत्तर हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलताम् ॐ हरिमर्कटाय स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन् नरः रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवं कवचस्मरणेनैव महाबलं वाप्नुयात् इति पंडित शिवदत्तमिश्र शास्त्री विरचिते हनुमद्रहस्ये सुदर्शनसंहितायां श्रीरामचन्द्र सीता प्रोक्तं पंचमुख हनुमत्कवचं सम्पूर्णम्।